नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रे चिकन्गुनिया प्रभृतिषु मशकजन्यरोगेषु प्रतिवर्षं बृहती वर्धनाः एव सञ्जायन्ते। शास्त्रीयपरिहारार्थम् एतदर्थं गवेषकाः यज्ञानि कुर्वन्ति च। शुद्धीकृते गोमूत्रे अन्तर्गताः बयो एक्टिव् संयुक्ताः चिकन्गुनिया रोगावस्थायां आंटीवैरस रूपेण प्रवर्तन्ते इति रूर्केला IIT गवेषकसङ्घाः तेषां शास्त्रमासिक्यायां प्रसिद्धीकृताः सन्ति। रूर्केला बायोसैन्स् सङ्घमेधाविनः प्रोफेसर् शैली टोमर् महाभागायाः नेतृत्वे एव नूतनगवेषणविषये पठनं चर्चां च कृतवन्तः आसन्। सुरक्षितरीत्या शुद्धीकृतं गोमूत्रम् उपयुज्य कृतं तेषां पठनं चिकन्गुनिया रोगेण व्याप्तं वैराणां विरुद्ध्य प्रतिरोधं करोति इति निरीक्ष्यते स्म। भारतराष्ट्र उन्मादकवस्तूनां शृङ्खलान् सम्पूर्णतया नाशयितुं सविपुलं कर्मपद्धतिमाविष्कृत्य केन्द्रसर्वकारः केरळराज्ये वर्तमानकाले सर्वकारेण प्रवृत्तिपथम् आनीतस्य ऑपरेशन् तूफान् इति उन्मादकवस्तूनां ग्राहणरीति एव केन्द्रसर्वकारः अपि अवलम्बते। उन्मादकवस्तूनि विरुद्ध्य नार्कोटिक् कंट्रोल विजन डॉक्युमेंटरी इति पद्धत्याः उद्घाटनम् आगामिनि दिने केन्द्रगृहमन्त्री श्री अमित शाह महोदयः विधास्यति। आगामिनि 3 वर्षेभ्यः लक्ष्यीकृत्य एव पद्धत्याः आसूत्रणम् इति सोऽयं प्रास्तौत्। एतदनुसृत्य आराज्यं निगृहीतानां 6,000 कोटि रूप्यकाणाम् उन्मादकवस्तूनां सम्पूर्णनाशनम् आगामिनि दिने भविष्यतीति च सः प्रस्तौति स्म। धन्यवादः।